ओम मुनित्रयं नमस्कृत्य सुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयते तराम्। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र प्रत्ययस्वरप्रकरणं पठन्तः स्मः। प्रत्ययस्वरप्रकरणस्यास्य अस्माकं क्रमे प्रथमः पाठः गतपाठः प्रवृत्तः। अत्र सर्वादौ अस्माभिः सूत्रं पठितम् आद्युदात्तश्च इति। अस्य सूत्रस्य अर्थः दृष्टः। प्रत्ययः आद्युदात्तः एव स्यात्। अग्निः कर्तव्यम् इति उदाहरणद्वयं तत्र दृष्टम्। अत्र क्रमशः नि इति प्रत्ययः तव्य इति प्रत्ययश्च आद्युदात्ततां भजते। तव्यत् इति तु तित्स्वरत्वं भजते इति पठितं। ततः अग्रिमं सूत्रं पठितम् अनुदात्तौ सुप्पितौ इति। तत्र सुप् प्रत्ययाः पित् प्रत्ययाः च ये भवन्ति ते अनुदात्ताः भवन्ति, अथवा सुप्रत्ययः पित् प्रत्ययः च यः भवति सः अनुदात्तः भवति इति अस्य अर्थः भवति। आद्युदात्तश्च इत्यस्य अयम् अपवादः। यज्ञस्य इति उदाहरणं दृष्टं। नयो युच्छति इति च शक्तिपोः अनुदात्तत्वे स्वरितप्रचयौ ति इत्यत्र नाम युच्छति इत्यत्र ति इत्यस्य विद्यमानस्य भवतः नाम तत्र प्रचयः भवति इति च तत्र सविस्तरं स्वरचर्चा अस्माभिः क्रमशः कृता। ततः अग्रिमं सूत्रं पठितं चितः इति। चितः अन्तः उदात्तः स्यात् इति अर्थः अस्य सूत्रस्य दृष्टः। ततः तत्र वार्तिकमपि प्रकृते पठितं। चितः सप्रकृतेर्भवगजर्थम् इति। चितिप्रत्यये सति प्रकृतिप्रत्ययसमुदायान्तः उदात्तः वाच्यः इति अस्य अर्थः दृष्टः। नभन्तामन्यके समे अत्र अन्यके इति। यके सरस्वती मनु अत्र यके इति। तकत्सुते अत्र तकत् इति च उदाहरणं क्रमशः दृष्टम्। अन्तोदात्तता दृष्टा यथायथं शेषनिघातादिकं स्वरितविधानं च दृष्टम्। ततः अग्रिमं सूत्रं पठितं तद्धितस्य इति। चितः तद्धितस्य अन्तः उदात्तः स्यात् इति सूत्रस्य अर्थः पठितः। पूर्वेण सिद्धे नित्स्वरबाधनार्थम् इदं सूत्रं भवति इति तत्र पठितं। कौञ्जायनाः इति उदाहरणं च साधितम्। तद्धितान्तता प्रकृते कौञ्जायन इति शब्दस्य भवति, अतः अन्तोदात्तता अत्र पठिता। ततः शेषनिघातः अपि अत्र दृष्टः। ततः अग्रिमं सूत्रं पठितं कितः इति। कितः तद्धितस्य अन्तः उदात्तः इति सूत्रस्य अर्थः पठितः। तत्र यदाग्नेयः इति उदाहरणं पठितम्। आग्नेय इति किदन्ततां भजते इति कृत्वा अत्र अन्तोदात्तता ततः शेषनिघातः च अस्माभिः दृष्टः। ततः तिसृभ्यो जसः इति अग्रिमं सूत्रं पठितं। तत्र सूत्रस्य अर्थः दृष्टः यत् तिसृभ्यः परस्य जसः अन्तः उदात्तः स्यात् इति। ततः अग्रिमं सूत्रं पठितं सावेकाचस्तृतीयादिर्विभक्तिः इति। साविति सप्तमी विभक्तेः बहुवचनम् इत्युक्तं। ततः अर्थः उक्तः तत्र च यः एकाच् ततः परा तृतीयादिविभक्तिः आदिरुदात्ता भवति इति। अतः तत्र उदाहरणं दृष्टं वाचा विरूपः इति। तत्र वाच् इति शब्दः सुप्रत्यये परतः एकाचेव भवति, अनेकाच न भवति। अतः तत्र
तृतीया विभक्तिः आदृदात्तत्वं प्राप्नोति, ततः शेषनिघातः भवति, वकारात् परतः विद्यमानः आकारः अनुदात्तत्वं प्राप्नोति। अत्र दलकृत्यानि तु द्रष्टव्यानि वर्तन्ते। दलकृत्यानां दर्शनानन्तरमेव प्रकृते विषयस्य तत्र स्पष्टता भवति। ततः तत्र गतपाठस्य अन्ते व्याख्यापङ्क्तयः याः पठिताः ताः इत्थम् आसन्। आम्, तिस्र अर्थगतं बहुत्वं शब्दे आरोप्य बहुवचननिर्देशः तिसृभ्यः परस्य जसोन्त उदात्तः स्यात्। तिस्र इति अन्तोदात्तत्रिशब्दस्य स्थाने तिस्रादेशः स्थानिवद्भावात् अन्तोदात्तः। अनुदात्तौ सुप्पितौ इति जसनुदात्तः। अत्र अचिरऋतः इति रेफादेशे कृते उदात्तस्वरितयोर्यणः इति जसः स्वरितत्वं प्राप्तम् अनेन बाध्यते। सप्तमी बहुवचनमिति न प्रथमैकवचनं व्याख्यानात्। व्याख्यानं च लक्ष्यानुरोधेन इति अस्माभिः तत्र स्पष्टतायै उक्तमेव। इति एतावत्पर्यन्तः च व्याख्याभागः गते पाठे पठितः। अयम् अस्माकं क्रमे प्रत्ययस्वरप्रकरणस्य अस्य प्रथमः पाठः प्रवृत्तः अभूत्। अधुना तावत् तत्र प्रत्ययस्वरप्रकरणस्य अस्य द्वितीयः पाठः अस्माकं क्रमे आरब्धः भवति इति। ततः तत्र सावेकाचस्तृतीयादिर्विभक्तिः इति यत् सूत्रं वर्तते, तत् सूत्रस्थं दलकृत्यविचारं वयम् अधुना कुर्मः। तत्र उक्तं सौ किम् एवं खलु। तत्र सौ प्रत्यये परतः यः एकाच् भवति शब्दस्वरूपं, ततः परा तृतीयादिर्विभक्ति आदिरुदात्ता इत्युक्तं खलु। तर्हि तत्र कथयति, मूले पश्यन्तु, राज्ञ इत्यादौ एकाचोपि राजशब्दात् परस्य मा भूत् इति। एवं खलु। नाम प्रकृते टा इति विभक्तिः वर्तते क्व राज्ञा इत्यत्र। अतः टायाम् अपि परतः राजन् इति शब्दः यः वर्तते सः एकाच् भवति, सत्यं। परन्तु सुप्रत्यये परतः तु अयम् अनेकाच् भवति। सम्यक्। अतः राजन् इति प्रकृतिः यद्यपि मूलावस्थायाम् अनेकाच् भूता एव प्रकृते वर्तते, परन्तु टा इति यदा परतः प्रत्ययः विधीयते तदा अल्लोपो नः इत्यनेन अकारस्य लोपः भवति खलु। राज न आ, ततः श्चुत्वं राज न आ, राज्ञा इति शब्दं खलु निर्मामः वयम्। अतः प्रकृते एकाच् अस्ति चेदपि परतः सुप्रत्ययः नास्ति, टा प्रत्ययः अस्ति। टा प्रत्यये परतः अपि तत्र एकाचः राजन् इति एतस्य अल्लोपो नः इति विधानानन्तरं या प्रकृतिः राज्ञ इति अवशिष्टा वर्तते एकाच् रूपा, ततः परतः विद्यमानायाः विभक्तेः आद्युदात्तत्वं यथा न स्यात् तदर्थं सौ इत्युक्तम्। प्रकृते च सौ इति विभक्तिः नास्ति, प्रकृते टा इति विभक्तिः अस्ति इति न च विस्मर्तव्यम्। समीचीनम्। इति प्रकृते भवति कश्चन विशेषः, एतदर्थं सौ इति उक्तं। तदेव व्याख्याता कथयति, सौ इत्येतस्मिन् सति एकाचः परा तृतीयादिविभक्तिः उदात्ता भवति इत्यर्थः भवति इति। भवति चायमल्लोपे कृते एकाच्। एकाच् इत्यत्र चकारः हल्त्वेन पठनीयः। भवतां पुस्तके यदि दोषो नास्ति तर्हि क्लेशो नास्ति। सम्यक्। अतः किमुक्तं,
भवति चायम् अल्लोपे कृते एकाच् नाम एकाच् भवति इति भावः इति अत्र अस्ति कश्चन विशेषः। समीचीनम्। राज्ञो न तु राज्ञो नुते इत्यत्र तर्हि नाम अन्तोदात्तता न भवति एवं खलु, यत् उदाहरणं प्रकृते प्रदत्तं वर्तते। राज्ञो नुते राज्ञः इति पञ्चमी अथवा षष्ठीविभक्तौ एकवचनत्वम् अस्य भवति। अनुदात्तौ सुप्पितौ इत्यनेन तस्याः विभक्तेः अनुदात्तत्वं भवति इति भावः। सम्यक्। अग्रे कथयति एकाचः किम् सावेकाचस्तृतीयादिर्विभक्तिः। तत्र एकाचः इत्युच्यते खलु, तत् कुतः उच्यते नाम तृतीयादौ विभक्तौ परतः यथा वाचा इत्यत्र वाच् इति शब्दः एकाच् भवति इति साधितं खलु, तत् कुतः उच्यते इति चेत् अनेकाचः मा भूत्। तर्हि तत्र प्रत्युदाहरित व्याख्याता कृते राज इति मूले पश्यन्तु। एकाचः किं विधत्ते राजनीत्वे एवं खलु। कथयति राजशब्दः आद्युदात्तः कनिन्यु ऋषितक्षिरादिधन्विद्यु प्रतिदिवः इति कनिन् प्रत्ययान्तत्वात् नाम नित् प्रत्ययान्तता भवति अतः ङिनित्यादिनित्यमितेन आद्युदात्तता भवति। अस्तु। तर्हि दलकृत्यस्य विचारः वर्तते नाम सौ परतः सः नाम तत्र यः एकाच् नाम सौ प्रत्यये परतः सा प्रकृतिः एकाच् रूपा भवेत् इति भावः। एवं खलु। राजन् इति शब्दः सुप्रत्यये परतः एकाच् न भवति खलु। तत्र तु अनेके अचः वर्तन्ते न वा। अतः तृतीयादिषु विभक्तिषु अपि प्रकृते विभक्तेः तत्र अन्तोदात्तता सावेकाचस्तृतीयादिविभक्तिः इत्यनेन सूत्रेण न भवति इति भावः। परन्तु अनुदात्तौ सुप्पितौ इत्यनेन अनुदात्तत्वमेव भवति इति भावः। सम्यक्। अग्रिमं दलकृत्यं पश्यन्तु। तृतीयादिः किम् इत्युक्तं नाम तृतीयादिविभक्तिः एव तत्र आद्युदात्ततां भजते। ततः भिन्ना विभक्तिः प्रथमा अथवा द्वितीया वा न भवति इति भावः। तदेव कथयति ददर्शवाचम् इत्यस्ति। अत्र तर्हि आद्युदात्तता विभक्तेः न भवति अपितु अनुदात्तौ सुप्पितौ इत्यनेन अनुदात्तत्वमेव भवति इति भावः। ततः शेषनिघातः भवति उदात्तादनुदात्तस्य स्वरितः इति तानि च विधानानि प्रकृते यथा पूर्वं बोध्यानि। सम्यक्। इति अत्र अस्ति कश्चन विशेषः। सम्यक्। एवञ्च विविधैः दलकृत्यैः प्रकृते सूत्रस्य सम्पूर्णतया बोधः यथा स्यात् तदर्थं ग्रन्थकारेण दलकृत्यानि क्रमशः अस्माकं कृते बोधितानि। अधुना अग्रिमं सूत्रं वयं पठामः। तत्र अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति अन्तोदात्ता इति। मूले समग्रं सूत्रम् आदौ पठामः। अन्तोदात्तादुत्तरपदादन्यतरस्यामनित्यसमासे इति भवति। साक्षात् अव्यवहितम् अग्रिमं सूत्रमिदं भवति। तत्र अन्तोदात्तात् इति पञ्चमी विभक्तेः एकवचनान्तं पदं भवति। उत्तरपदात् इति द्वितीयं पदमपि पञ्चमी विभक्तेः एकवचनान्तं भवति। अन्यतरस्याम् इति विभक्तिप्रतिरूपकम् अव्ययं भवति विकल्पार्थद्योतकम्। अनित्यसमासे इति सप्तमी विभक्तेः एकवचनान्तं भवति। विग्रहः कथम्
अन्तः उदात्तः यस्य सः अन्तोदात्तः तस्मात् अन्तोदात्तात्। सम्यक्। ततः उत्तरञ्च तत्पदम् उत्तरपदं तस्मात् उत्तरपदात् कर्मधारय। नित्यश्चासु समासश्च नित्यसमासः न नित्यसमासः अनित्यसमासः कर्मधारय गर्भतत् नै तत्पुरुषः। समीचीनं। कर्षात्वतो घञोन्दोदात्तः इत्यतः उदात्तः इत्यनुवर्तते। सावेकाचः तृतीयादिर्विभक्तिः इत्यतः एकाचः तृतीयादिः विभक्तिः इति च अनुवर्तते। सम्यक्। तदेव कथयति व्याख्याता। एकाचः इति वर्तते तृतीयादिर्विभक्तिरिति च। सम्यक्। तृतीयादिः विभक्तिः इति चापि वर्तते, अर्थात् अनुवर्तते इति भावः। ततः नित्यशब्दः स्वर्यते तेन नित्याधिकारगतिर्भवतीत्याहुः इति। प्रकृते नित्यशब्दः यः वर्तते सः स्वरितः भवति। अतः इतः तत्र नित्यम् इत्येतस्य अधिकारः आरभ्यते इति आहुः इति कथयन्ति इति कथयति व्याख्याता खलु इत्यस्ति विषयः। तर्हि तत्र न एतत् सूत्रात् नित्यम् इति वा अथवा नित्यसमासाः यत्र यत्र उक्ताः समासप्रकरणे ते ग्राह्याः इति चिन्तयामः। पश्यामः। नित्याधिकारे इत्यादि अस्तु सूत्रार्थं पश्यामः। नित्याधिकारविहितसमासात् अन्यत्र यदुत्तरपदम् अन्तोदात्तम् एकाच् ततः परा तृतीयादिर्विभक्तिः उदात्ता वा स्यात् इति भावः। तर्हि इतः पूर्वं किम् उक्तवान् व्याख्याता? नित्यशब्दः स्वर्यते तेन नित्याधिकारगतिर्भवति इत्याहुः। नाम नित्याधिकारस्य गतिः प्रकृते भवति इति। अस्तु। नित्याधिकारे इत्यादि नाम नित्याधिकारविहितसमासात् अन्यत्र नाम तादृशाः समासाः ये नित्याधिकारेण विहिताः वर्तन्ते। नित्यम् इति अधिकारेण रहिताः ये समासाः वर्तन्ते। ततः अन्यत्र यः यत् अन्तोदात्तम् उत्तरपदम् एकाच् ततः या विभक्तिः तृतीयादिः विधीयते तस्याः विकल्पेन उदात्तता भवति इति अर्थः स्पष्टतया बुद्धौ स्थापनीयः। समीचीनम्। उदाहरणं पश्यामः। तत्र परमवाचा परमाचा सौवाक्चा कर्मधारय समासः भवति। अत्र पक्षे वाक्यमपि भवति। नित्यम् इति अयं समासः नास्ति वा न वा? नित्यसमासः बहुत्र विहितः खलु। अव्ययीभावसमासः क्वचित् नित्यतया विधीयते। नित्यं क्रीडाजीविकयोः इत्यादि विधानमपि वर्तते खलु। परन्तु कर्मधारयः नाम एतादृशविग्रहे परमाचासौ वाक्चा विशेषणसमासः यत्र वर्तते सः तु नित्यः नास्ति, अनित्यः वर्तते। अत्र पूर्वपदं यद् वर्तते तत् परम वर्तते, एकाच् च वर्तते उत्तरपदम् एकाच् वर्तते खलु। किमर्थं तत्र नित्याधिकारविहितात् समासात् विहितसमासादन्यत्र यदुत्तरपदम् अन्तोदात्तम् एकाच् नाम उत्तरपदम् अन्तोदात्तम् एकाच् च स्यात् वा न वा? वाच् इति अस्ति एव। ततः परतः या विभक्तिः विधीयते तस्याः विभक्तेः अन्तोदात्तादुत्तरपदादन्यतरस्यां नित्यसमासीत्यनेन उदात्तविधानं भवति। अतः परमवाचा इत्यत्र यः आ इति अस्ति अन्त्यः अच् तस्य उदात्तविधानात् परं शेषनिघातः भवति, अन्येषाम् अनुदात्तत्वं भवति। अन्ये सर्वेपि स्वराः अत्र अनुदात्तभूताः भवन्ति इति च अवगन्तव्यम्।
व्याख्याता अत्र विस्तरेण कांश्चन विचारान् कथयन्नस्ति। तान् विचारान् यथामति पश्यामः, अवगन्तुं यत्नं कुर्मः। तत्र कथयति अनित्यसमासे किं दलकृत्यं प्रस्तौति। अग्निचित् अग्नौ च इति क्विप् प्रत्ययः, नाम अग्नि उपपदे चिधातोः अग्नौ च इत्यनेन क्विप् प्रत्ययः क्रियते। उपपदसमासः, उपपदमतिङ् इत्यनेन प्रकृते उपपदसमासो भवति। गतिकारकोपपदात् कृत् इति कृदुत्तरपदप्रकृतिस्वरेण चिच्छब्दः उदात्तः। एवं खलु प्रकृते नित्यसमासः भवति। वानव अतः प्रकृते चिच्छब्दः उदात्तः भवति। अतः अन्तोदात्तात् उत्तरपदादन्यतरस्याम् अनित्यसमासे इत्यनेन प्रकृते अन्तोदात् नाम तृतीयादिविभक्तिः या भवति सा उदात्ता न भवति इति भावः। अपि च गतसूत्रेणापि तृतीयादिविभक्तिः वा उदात्ता भवति, विकल्पेन उदात्ततां भजते इति भावः। अन्यथा अनुदात्तौ सुप्पितौ इत्यनेन इत्यस्य तु प्रवृत्तिः भवत्येव इत्यस्ति विषयः। सूत्रार्थकरणसमये अधिकारग्रहणं कुतः तत् कथयति व्याख्या। अधिकारग्रहणं किं? विग्रहाभावमात्रेण यो नित्यसमासस्तत्र पर्युदासो मा भूत्। विग्रहः न सम्भवति, अस्वपदविग्रहः न सम्भवति, अथवा स्वपदविग्रहः एव न सम्भवति यस्य, तादृशः समासः अपि नित्यः भवति खलु। अतः तत्र अयं पर्युदासः नित्यसमासः, तत्र अयं पर्युदासः न भवेत्। कः पर्युदासः? अनित्यसमासे इति पर्युदासः न स्यात्। तत्र प्रत्युदाह्रियते। अवाचा ब्राह्मणेन कथयति बहुव्रीहौ नैंसुभ्याम् इत्यन्तोदात्तत्वं तत्समासप्रकरणे अग्रे पठिष्यते। कथयति अत्र विभक्तेः वैकल्पिकः उदात्तः भवत्येव, नाम पर्युदासः न प्रवर्तते। अनित्यसमासे इति न प्रवर्तते, न नित्यसमासे इति पर्युदासः न प्रवर्तते, एवं खलु। अग्रे कथयति अन्तोदात्तात् किम्, एवं खलु। अन्तोदात्तात् इत्युक्तम् अवाचा नै समासोऽयं न तु बहुव्रीहिः, न वाचा अवाचा, न वाक् अवाक् तया अवाचा इति। तेन नैसुभ्याम् इति अन्तोदात्तत्वं न भवति, किन्तु अव्ययपूर्वपदप्रकृतिस्वरः एव भवति इत्यर्थः, एवं खलु। एतदर्थम् अन्तोदात्तत्वम् इत्युक्तम्। अग्रे कथयति उत्तरपदग्रहणं कुतः तद्विषये कथयति। उत्तरपदग्रहणं तु एकाच्त्वेन उत्तरपदं विशेषयितुम्, अन्यथा समासविशेषणं स्यात्। तथा च शुनः ऊर्क् च श्वोर्क् इत्यादौ एव अयं विधिः स्यात्। एतदर्थम् उत्तरपदग्रहणं कृतं वर्तते इति कथयति व्याख्याता। ततः एकाच् किं राजदृषदा, खलु। अत्र दृषद् इति उत्तरपदम् एकाच् नास्ति। षष्ठीसमासः टाप् भवति क्व राजदृषदा इत्यत्र। इमानि सर्वाणि दलकृत्यानि मूले नोक्तानि, परन्तु व्याख्यात्र शेखरग्रन्थमनुसृत्य इमानि दलकृत्यानि उक्तानि। तदेव समासादिज्ञानं पूर्वं यदि सम्यक्तया बुद्धौ अस्ति, तदेव समासादिज्ञानं यदि पूर्वं यत् कृतं तत् सम्यक्तया बुद्धौ यदि अस्ति, तर्हि प्रकृते एतेषां दलकृत्यानाम् अवगमनमपि साधु भवितुम् अर्हत्येव। आम्, समासस्वरविधानं किञ्चन यदुक्तं तद् तु अग्रे आगमिष्यति, अग्रे अस्माभिः पठिष्यते एव। अलम् एतावता विचारेण प्रकृते। अग्रिमं सूत्रम् अधुना पठामः। अग्रे सूत्रं भवति मूले
अञ्चेश्छन्दस्य सर्वनामस्थानम् इति। अत्र अञ्चेः इति षष्ठीविभक्तेः एकवचनान्तं पदं भवति। छन्दसि इति सप्तमीविभक्तेः एकवचनान्तं भवति। असर्वनामस्थानम् इति प्रथमाविभक्तेः एकवचनान्तं भवति। कर्षात् पदो घञोन्त उदात्तः इत्यतः उदात्तः इत्यनुवर्तते। सावेका च तृतीयादिर्विभक्तिः इत्यतः विभक्तिः इति चानुवर्तते। सूत्रस्य अर्थः द्रष्टव्यः। मूले कथयति अञ्चेः परा विभक्तिरुदात्ता इति। अञ्चेश्छन्दस्य असर्वनामस्थानम् इत्यपि नाम छन्दसि अर्थात् वेदविषये गम्यमाने अञ्चधातोः परतः असर्वनामस्थानविभक्तिः या वर्तते तस्याः उदात्तता भवति। एवं खलु, अन्यथा अनुदात्तो सुप्पितो इति प्राप्तं भवति खलु इति भावः। सम्यक्। अग्रे किं कथयति तत् पश्यामः। अत्र लक्ष्यं तु यद्यपि अस्ति, आदौ उदाहरणमेव तर्हि पश्यामः वा। इन्द्रो दधीचः इत्यस्ति खलु। तत्र इन्द्रो दधीचः, दधि अञ्चति इति विग्रहे दधि उपपदात् अन्नच् इति धातोः ऋत्युक्तदृक्सृग्दिगृष्णिकञ्चुजुगृञ्चाञ्च इत्यनेन सूत्रेण क्विन् प्रत्ययः भवति। अनिदितां हलोक्तः याक्निति इत्यनेन धातोः नकारस्य लोपः भवति। दधि अच्, अचः इत्यनेन धातोः अकारस्य लोपः भवति। दधि च असर्वनामस्थानविभक्तिः शस् विभक्तिः परतः आगच्छति। दधि च अस्। चौ इत्यनेन दधि इत्यत्र विद्यमानस्य इकारस्य दीर्घः भवति। दधीचस्। सस्य ऋत्विसर्गः सति दधीचः इति साध्यते। तत्र अञ्चधातोः परतः विभक्तिः शस् इति अस्ति खलु, तस्याः यः अकारः वर्तते तस्याः अञ्चेश्छन्दस्य सर्वनामस्थानम् इत्यनेन उदात्तता भवति। ततः शेषनिघातः भवति। दकारात् परतः अकारः, धकाराच्च परतः यः ईकारः तस्य अनुदात्तत्वं भवति इति भावः। सम्यक्। इन्द्रो दधीचः इति। ततः अग्रे किं कथयति इति पश्यामः। तद् व्याख्याता किं कथयति इति आदौ पश्यामः। दध्यञ्चते ऋत्विग् आदिना नाम इत्यादिना सूत्रेण क्विन् अनिदितामिति न लोपः, अचः इत्यकारलोपः, चौ इति दीर्घत्वम्। अत्र चौ इति पूर्वपदात् अन्तोदात्तत्वं प्राप्तम्। एवं खलु। अतः तन्न भवति, परन्तु विभक्तिः या भवति सा उदात्ता भवति इति भावः। एवं खलु। अग्रे किं कथयति इति पश्यामः। मूले काचित् पङ्क्तिः वर्तते। व्याख्याता तु कथयति शस्परिग्रहार्थमिति। तृतीयादिः इति अनुवर्तमाने असर्वनामस्थानग्रहणं शस्परिग्रहार्थम्। अन्यथा तृतीयादिः इत्यस्य एव अनुवृत्त्या अत्र सूत्रार्थः क्रियेत तर्हि शसः ग्रहणं न खलु स्यात्, अपेक्षितं तु तदपि इति भावः न वा। व्याख्याता कथयति शसादिग्रहणं तु न कृतं, नपुंसके शसि मा भूत् इति। सुटि च यथा स्यात्, नपुंसकलिङ्गे सुट् अनपुंसकस्य इति खलु उच्यते। अतः तत्र अपि नाम अनपुंसकस्य यः सुट् भवति तस्य सर्वनामस्थानसंज्ञा भवति खलु। सुट् अनपुंसकस्य तर्हि प्रकृते किमुक्तम्? अञ्चेश्छन्दसि असर्वनामस्थाने न सर्वनामस्थानसंज्ञकः सः नापेक्षितः। अतः शसादिग्रहणं यदि क्रियेत, शसादिग्रहणं तु न कृतं, नपुंसके शसि मा भूत् नाम तत्र असर्वनामस्थाने एतदर्थमेव उक्तं येन नपुंसकलिङ्गे शसि परतः न भवेत् इति। सूटि च यथा स्यात्। सूटि तु यथा भवेत्। किम्? अञ्चेः परा या विभक्तिः सा उदात्ता यथा स्यात्।
खलु। अतः शसादिग्रहणम् अकृत्वा तत्र असर्वनामस्थानम् इत्युक्तमिति भावः इति दलकृत्यानां बोधनं व्याख्यात्रा प्रकृते सुष्ठु कारितम्। नपुंसकलिङ्गे उदाहरणान्तराणि अत्र द्रष्टव्यानि। अस्तु, ततः तत्र अग्रिमं सूत्रम् अधुना वयं पठामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति। ऊडिदं मूले सूत्रं भवति ऊडिदं पदाद्यप्पुम्रैद्युभ्यः। असकृतपूर्वमिदं सूत्रम् अस्माभिः श्रुतं व्याख्यादिषु। पठ्यते अधुना। सूत्रस्य पदच्छेदः आदौ द्रष्टव्यः। तत्र ऊडिदं पदाद्यप्पुम्रैद्युभ्यः एवं खलु। ऊडिदं पदाद्यप्पुम्रैद्युभ्यः इति खलु। म्रैद्युभ्यः इति पञ्चमी विभक्तेः बहुवचनान्तं भवति एवं खलु। तर्हि प्रकृते कथं विग्रहः कर्तव्यः इति चेत् तत्र ऊठ च इदं च पदादिश्च अप् च पुं च रै च दिव् च एतेषाम् इतरेतरयोगद्वन्द्वः भवति। पदादि इत्यत्र पद आदिः येषान्ते पदादयः इत्येवं विग्रहः कर्तव्यः। ऊडिदं पदाद्यप्पुम्रैद्युभ्यः अथवा ऊडिदं पदाद्यप्पुम्रैदिवः तेभ्यः ऊडिदं पदाद्यप्पुम्रैद्युभ्यः ऊडिदं पदाद्यप्पुम्रैद्युभ्यः इति एवं विग्रहः अत्र ज्ञेयः। तर्हि के विषयाः अत्र? ऊठ इदं पदादिः अप् पुं रै दिव् सप्त एते सन्ति। सम्यक्। पञ्चमी विभक्तेः बहुवचनान्तमिदं पदं भवति। एकपदात्मकम् इदं सूत्रं भवति। अन्तोदात्तादुत्तरपदादन्यदर्शयामनित्यसमासे इत्यतः अन्तोदात्तात् इत्यनुवर्तते। अञ्चेश्छन्दस्य सर्वनामस्थानम् इत्यतः सर्वनामस्थानमित्यनुवर्तते। कर्षात् त्वतो घञोन्तोदात्तः इत्यतः उदात्तः इत्यनुवर्तते। सावेकाचस्त्रितयाद्विभक्ति इत्यतः विभक्तिः इति अनुवर्तते। सूत्रस्य अर्थः द्रष्टव्यः। तत्र एभ्यः सर्वनामस्थानविभक्तिः उदात्ता इति। नाम ऊठादयः ये वर्तन्ते एभ्यः परतः सर्वनामस्थानविभक्तिः या भवति सा उदात्ता भवति। सम्यक्। व्याख्याता कथयति अत्रैकाचः इति वर्तते। अन्तोदात्तादिति च एकाज अन्तोदात्तेभ्यः परा सर्वनामविभक्तिरुदात्ता स्यात् इति। एकाच अन्तोदात्तेभ्यः परा नाम अन्तोदात्तः यः ऊठ इदं पदादिः अप् पुं रै दिव् एतेभ्यः परतः विभक्तेः उदात्तत्वं भवति इति भावः। क्रमशः उदाहरणानि द्रक्ष्यामः। ऊठः परतः विभक्तेः उदात्तत्वविधानम् उच्यते। असर्वनामस्थानविभक्तेः उदात्तत्वविधानं विधानयुक्तम् उदाहरणमुच्यते। पृष्ठौहः इति। पृष्ठौहः पृष्ठौहा इति। सम्यक्। तत्र व्याख्याता कथयति छन्दसि सहः अहश्च इति णुः। सम्यक्। प्रकृते पृष्ठं वहति इति विग्रहे पृष्ठ इति उपपदात् वह इति धातोः णिप्रत्ययः क्रियते। उपधाध्यादिकं कृत्वा पृष्ठवाः इति शब्दः सिद्धः भवति। न वा? स च शब्दः पूर्वम् अस्माभिः विस्तरेण साधित एव अस्ति। ततः
शस् इति विभक्तिः भवति। व्याख्याता कथति उपपदसमासे पृष्ठवाह शब्दः गतिकारकोपदातकृति अन्तोदात्तः। गतिकारकोपपदातकृत् इति पठिष्यते अग्रे। एतेन अन्तोदात्तता भवति। सम्यक्। पृष्ठवाह शब्दस्य अत्र पृष्ठौः शब्दस्य अनेकाच्त्वेपि ऊठशब्दस्य एकाच्त्वमेव। सम्यक्। आं तर्हि किं भवति? पृष्ठवाह शस् इति भवति खलु। भस्य वाह इत्यनेन सम्प्रसारणम् ऊठ् भवति। पूर्वरूपादिकं कृत्वा पृष्ठ ऊह अस् वृद्धिः इत्यदत्युट्सु पृष्ठौः अस् पृष्ठौहः इति भवति। पृष्ठौः अस् इत्यवस्थायामेव ऊडिदं पदाद्यप्पु म्रैज्युभ्यः इत्यनेन सूत्रेण असः नाम शसः यः अस् अवशिष्टः तस्य यः अकारः तस्य उदात्तता भवति। ततः शेषनिघातः नाम पृष्ठौ इत्यत्र विद्यमानानयोः अचोः अनुदात्तता भवति। एवं रीत्या अन्यासु विभक्तिष्वपि तत्र अवगन्तव्यं भवति। अग्रे कथयति ऊढ्युपदः ग्रहणं कर्तव्यम् इति अस्ति वार्तिकम्। उपधः भूतः ऊठ् गृह्यते न तु अन्त्य इत्यर्थः। उपधः भूतः यः ऊठ् वर्तते स एव अत्र गृह्यते। पृष्ठौः अस् इत्यत्र यः ऊठ् वर्तते सः हकारात् पूर्वं वर्तते। वृद्ध्या तत्र औकारः जातः वर्तते, परन्तु ऊठः तु ऊ इत्येव खलु अवशिष्टः वर्तते तत्र इति कृत्वा प्रकृते तत्र उपधा भूतः एव यः ऊठः सः ग्राह्यः, अन्त्यः न ग्राह्यः इति वार्तिककृता उच्यते। समीचीनम्। ततः किं प्रयोजनम्? इहमाभूत् अक्षद्युवा अक्षद्युवे एवं खलु इत्यस्ति। तदेव व्याख्याता कथयति पञ्चमी निर्देशात् परस्यैव ग्रहणे प्राप्ते वचनम् इति। क्व ऊडिदं पदाद्युपमैद्युभ्यः इति पञ्चमी अस्ति, अतः परस्यैव प्राप्ते इदं वचनमुच्यते। किम्? ऊढ्युपदः ग्रहणं कर्तव्यम्। उपधाभूतः ऊठ् गृह्यते न तु अन्यः इत्यर्थः। तेन अक्षद्युः इत्यादौ विभक्तेः आद्युदात्तत्वं न। अत्र हि अक्षैर्दीव्यति क्विप् अन्तरङ्गत्वात् ऊठ् यण् उपपदसमासत्वात् कृत्स्वरेण अन्तोदात्तत्वम्। अस्तु अस्तु अस्तु, परन्तु मूले कः प्रयोगः दत्तः अस्ति? अक्षद्युवा इत्यत्र आदौ विचारं कुर्मः। तृतीया विभक्तेः एकवचने अक्षद्युवा इति भवति। चतुर्थी विभक्तेः एकवचने च अक्षद्युवे इति प्रदत्तं वर्तते। एवं खलु। अतः प्रकृते अक्षद्युवा अक्षद्युवे इत्यत्र असर्वनामस्थानविभक्तेः दात्तत्वं यथा न स्यात् तदर्थम् ऊठ्युपदः ग्रहणमिति उक्तम् इति भावः। अक्षद्दिव इति शब्दात् नाम अक्षद्दिव अक्षपूर्वकात् दिवधातुः क्विप् प्रत्ययः क्रियते। एवं खलु। अत्र क्विपः विवक्षायामेव छोः षूडनुनासिके इत्यनेन अनुदात्तः ऊठ् इति विधीयते। सम्यक्। स च दिव इत्यस्य वकारस्य स्थाने भवति। अक्षदि ऊ ततः यण् भवति अक्षद्यू मानवः उपपदसमासः अपि भवति। ततः कृत्स्वरेण अत्र अन्तोदात्तता भवति। तद् अग्रे पठिष्यते। प्रकृते यः ऊठ् वर्तते सः उपधा भूतः नास्ति। अतः उपधाग्रहणसामर्थ्यात् वार्तिके प्रकृतसूत्रस्य प्रवृत्तिः न भवति। असर्वनामस्थानविभक्तेः उदात्तविधानमपि न भविष्यति उभयत्रापि। सम्यक्।
इति अस्ति विशेषः। अपितु अनुदात्तौ सुप्पितौ इत्यनेन अनुदात्तत्वमेव भवति, ततः शेषनिघातः, ततः उदात्तादनुदात्तस्य स्वरितः इत्यादीनां यथा यथम् अत्र प्रवृत्तिः अवगन्तव्या। सम्यक् इत्यस्ति विशेषः। ततः अधुना व्याख्याता किं कथयन् आसीत् इति पश्यामः। तेन अक्षद्युः, सः अत्र अक्षद्युः इति अक्षद्युः इत्यपि उदाहरणं भवितुमर्हति वा? न, अक्षद्युः इति तु प्रथमाविभक्तेः एकवचनं स्यात्, तस्याः तु सर्वनामस्थानविभक्तित्वं भवति खलु। असर्वनामस्थानविभक्तिविषये इदमुच्यमानमस्ति। पश्यामः किं वदति एष। तेन अक्षद्युः इत्यादौ विभक्तेः आद्युदात्तत्वं न, अत्र हि अक्षैर्दीव्यति इति क्विप्, अन्तरङ्गत्वात् ऊठ् यण उपपदसमासत्वात् कृत्स्वरेण अन्तोदात्तोऽयं। किमर्थं? मूले अक्षद्युवा अक्षद्युवे इति यदुदाहरणद्वयं दत्तं वर्तते, प्रत्युदाहरणत्वेन यद् नाम वार्तिकस्य उदाहरणत्वेन यद् उपस्थापितं वर्तते, तदेव व्याख्यात्रा कुतः न उच्यते? यतः एभ्यः असर्वनामस्थानविभक्तिरुदात्ता। अक्षद्युः इत्यत्र तु प्रथमाविभक्तेः एकवचनं चेत् असर्वनामस्थानविभक्तिपरकत्वं न भवति खलु। शेखरे सम्यक् उक्तं, पश्यन्तु। अक्षद्युवेति अत्र क्वपि विवक्षिते ऊडनुदात्तो निपात्यते। अतः तत्र व्याख्यात्रा यदुक्तम् अक्षद्युः इति उदाहरणं तद् द्रष्टव्यं, तत् चिन्तनीयं। मूलस्थम् उदाहरणमादाय एव समन्वयनं न कृतं, कुतः न कृतम् इति द्रष्टव्यम्। अस्तु, अथवा अत्र मम अवगमने इतोपि न्यूनता भवितुमर्हति, भवन्तः स्वधीयः यथा तत्त्वमेव ग्रहणं कुर्युः इति भावयामि। किमुक्तम्? ऊढ्, ततः सूत्रे किमस्ति? इदं। तत्र सन्धिकार्यवशात् ऊठः टकारस्य डकारः श्रूयते, ऊडिदम्, एवं खलु, जष्ट्वादिकं कृत्वा। ततः इदम् इति वर्तते, तस्य उदाहरणं वर्तते इदम् इति तावदेव। सम्यक्। किमुक्तम्? एभ्यः असर्वनामस्थानविभक्तिः उदात्ता भवति। अतः प्रकृते इदम् इत्यत्र अस्मात् विहिता या विभक्तिः, सा विभक्तिः उदात्ता भवति। एभ्यः असर्वनामस्थानविभक्तिः उदात्ता। इदमिति नपुंसकलिङ्गे वर्तते खलु। सुडनपुंसकस्य अनपुंसकस्य सुड् सर्वनामस्थानसंज्ञकं भवति। अत्र सर्वनामस्थानसंज्ञा तु नास्ति एव, न वा? नैव क्षन्तव्यः, इदम् उदाहरणं न भवति वस्तुतः। इदम् इत्येतदादाय उदाहरणमुच्यते इति अत्र अवगन्तव्यम्। अतः इदमेतदनन्तरं पूर्णविरामः न डैश् इति यदुच्यते खलु आधुनिकभाषया, तत् स्थापनीयम्। अतः उदाहरणं किं भवति? एभिर्नृभिर्नृतमः। अत्र एभिः इत्यत्र अस्ति विचारः। तृतीयविभक्ते बहुवचनान्तता भवति। एभिः इत्यत्र मूलशब्दः इदमिति भवति। अतः प्रकृते ऊडिदं पदाद्यप्पुमरेद्युद्भ्यः इत्यनेन भि इत्यस्य यः इकारः सः उदात्तः भवति। ततः शेषनिघातत्वेन एकारस्य अनुदात्तता भवति। उदात्तविधानं प्रकृतसूत्रद्वारा, अन्यथा अनुदात्तौ सुप्पितौ इति प्राप्तमासीत् इति भावः। सम्यक् इति अस्ति विषयः। ततः प्रकृते उच्यते अन्वादेशेन। एकस्मिन् कार्ये संलग्नस्य कार्यान्तरे प्रवर्तनम् इति किमपि पूर्वम् अन्वादेशलक्षणं पठितमासीत् खलु। क्व इदमोन्वादेशेषनुदात्तस्तृतीयादौ। अतः सः अन्वादेशः प्रकृते स्मर्तव्यः। किमुच्यते? अन्वादेशेन अन्तोदात्तात् इत्यनुवृत्तेः। किमुच्यते? अन्वादेशेन अन्तोदात्तात् इत्यनुवृत्तेः, न च तत्र अन्तोदात्तताप्यस्ति इति वाच्यम्। इदमोन्वादेशेषनुदात्तस्तृतीयादौ इति सूत्रेण अनुदात्तस्य अशोविधानात्। अन्वादेशेन इत्यस्य अर्थः कः? नाम अन्वादेशप्रसङ्गे इदम् इति शब्दस्य या विभक्तिः तस्याः विभक्तेः
उदात्तविधानं न भवति इति भावः। ततः अग्रे उक्तवान् खलु अन्तोदात्तादित्यनुवृत्तेः, यतः प्राक्तनसूत्रात् प्रकृते अन्तोदात्तात् इत्यस्य अनुवर्तनं भवति खलु। अतः एव सावेकाचस्तृतीयादिर्विभक्ति इत्यनेन प्रकृते उदात्तविधानं न भवति। यदि भवेत् तर्हि अन्तोदात्तात् इति यः अधिकारः तस्य वैयर्थ्यापत्तिः खलु, एवं खलु। यदि एवमुच्येत यत् तस्मिन् सूत्रेपि अन्तोदात्तता वर्तते तर्हि तत् कथनं तु न युज्यते। कुतः तत् कथयति? न च तत्र अन्तोदात्तताप्यस्ति इति वाच्यम्। इदमोन्वादेशे अनुदात्तस्तृतीयादौ इति सूत्रेण अनुदात्तस्य अशोविधानात्, नाम इदमोन्वादेशे अनुदात्तस्तृतीयादौ इत्यनेन यः अनुदात्तः इत्यनेन यः अशविहितः वर्तते सः अनुदात्तः विधीयते। साक्षात् सूत्रे एव उक्तं खलु इदमोन्वादेशे अनुदात्तः तृतीयादौ इत्यस्ति। व्याख्याता अत्र किं कथयति इति पश्यामः। अतएव सावेकाचस्तृतीयादिर्विभक्तिः इति स्वरोपिना यदि स्यात् तर्हि इह अन्तोदात्ताधिकारो व्यर्थः स्यात् इति भावः। सम्यक्। अधुना अन्वादेशे उदात्तता न भवति इत्येतस्य उदाहरणमुच्यमानं वर्तते। प्रते बभ्रू इति व्याख्याता कथयति। प्रते बभ्रू माभ्याङ्गा अनु इत्यस्ति। तर्हि तत्र प्रकृते नाम प्रते बभ्रू नाम त्वदर्थं बभ्रू वर्तते इति भावः। माभ्याङ्गा अनु गौः मा भूत्। अतः प्रकृते वाक्यद्वयेन एकस्य वाक्यस्य पूर्तिः भवति। अतः अन्वादेशः प्रकृते वर्तते। कथितानुकथितमपि अन्वादेशः भवति। सम्यक्। माभ्याम् इत्यत्र मा आभ्याम् इत्येवं रीत्या पदच्छेदः अवगन्तव्यः। तत्र आभ्याम् इत्यत्र मूलशब्दः वर्तते इदं। तृतीयाविभक्तेः द्विवचनान्तं तत्र वर्तते। प्रकृते अन्वादेशः अस्ति इति कृत्वा तृतीया या विभक्तिः वर्तते तस्याः उदात्तता न भवति। केन? ऊडिदं पदाद्यपुम्रैद्युभ्यः इत्यनेन इति भावः। सम्यक्। व्याख्याता किं कथयति पश्यामः। प्रते बभ्रू इति भिन्ना ऋक् अन्वादेशप्रदर्शनार्थं माभ्याम् इत्यत्र उक्ता। सम्यक्। माभ्याम् इति अत्र पूर्वार्धर्चे बभ्रूशब्देन उक्तयोः इह इदमा परामर्शे नाम इदमित्यनेन परामर्शे अपि अन्वादेशः अस्त्येव। अन्वादेशश्च कथितानुकथितमात्रं न तु इदमा कथितः न तु इदमा कथितस्य इदमा एव अनुकथनम् इति भाष्योक्तेः। अन्वादेशश्च प्रकृते कथित अनुकथनं कथितस्य अनुकथनं कथित अनुकथितं मात्रं कथितस्य कृते अनुकथितवचनम् अपि अन्वादेशत्वेन प्रयुज्यते इति भावः। सम्यक्। इत्यस्ति प्रकृते विशेषः। एवं खलु। इदानीं नाम ऊठविषये उदाहरणं दृष्टं, ततः इदं शब्दस्य विषये विस्तरेण चर्चा कृता। अग्रिमः विषयः भवति पदादयः। पद आदौ येषान्ते पदादयः इति विग्रहः कृतः खलु। के एते पदादयः? तं विषयं ग्रन्थकारः स्वयमेव स्फुटीकुर्वन्नस्ति। तदधुना पश्यामः। सम्यक्। कथयति। व्याख्याता इङ्गितं करोति। षट्पदादय इति मूले पश्यामः। पद्दन्नोमासृन्निष इति षट्पदादयः। पद्दन्नोमासृन्निषदन्यूषन् दोषन्यकिञ्चकन्नोदन्ना सञ्छस्प्रवृत्तिषु इति सूत्रं पूर्वं पठितं खलु। तत्र पद् इत्येतम् अपि आहत्य षडेते भवन्ति। पद्, दत्, नस्, मास्, हृत्, निष्
एतेषां ग्रहणं भवति। न तु ततः परे एकाच इत्यनुवृत्तेः, नाम प्रकृते तत्र एकाचः इत्येतस्यापि अनुवर्तनं भवति। सा एकाचस्तृतीयादिर्विभक्तिः इति। अतः ततः परतः विद्यमानाः तु पदादिषु अनेकाचः वर्तन्ते, अतः एतेव षट् अत्र गृह्यन्ते इति भावः। एवं खलु? तर्हि एतेभ्यः परा असर्वनामस्थानविभक्तिः या भवति सा उदात्ता भवति इति अर्थः च न विस्मर्तव्यः। सम्यक्। क्रमशः उदाह्रियते। पद्भ्यां भूमिः इत्यस्ति। पाद इति शब्दात् भ्याम् इति प्रत्ययः भवति, असर्वनामस्थानविभक्तिः सा भवति। पद्दन्नुमासन्नषदनित्यनेन पाद इत्येतस्य स्थाने पद् इति अयम् आदेशः भवति। सम्यक्। पद्भ्याम् इत्यवस्थायां प्रकृतसूत्रेण भ्याम् इत्यस्य यः आकारः तस्य उदात्तता भवति, ततः शेषनिघातः। अन्यथा अनुदात्तौ सुप्पितौ इति प्रवर्तते स्म, अथवा अन्यः विधिः वा यथा यथं यदि प्राप्नोति तर्हि चिन्तयितुं शक्यः। अग्रे दद्भिर्न जिह्वा इत्यस्ति। दन्तभिस्, दन्त इत्येतस्य स्थाने पद्दन्नुमासन्निषदनित्यनेन दत् इति आदेशः भवति। दत्भिस् एवं खलु? जष्ट्वादिकं कृत्वा दद्भिः इति जायते। ततः ऊर्दम्पदाद्यपुम्रैद्युभ्यः इत्यनेन भी इत्यस्य इकारः उदात्तः भवति, ततः शेषनिघातः भवति। दकारात् परतः विद्यमानः आकारः अनुदात्तः भवति। अहरहर्जायते मासि मासि इत्यस्ति। अत्र ततः पूर्वं पद्दन्नो मास् एवं मास् इत्यस्य इदम् उदाहरणं भवति खलु। परन्तु अत्र मम पुस्तके नस् इति आदेशस्य उदाहरणं न दृश्यते। पददत नस् मास् हृत् निश् एवं खलु। अतः तत्र नसोप्राणाः इति पाठभेदे दृश्यते तदुदाहरणम्। अतः नासिका इत्यस्मात् शस् पद्दन्नुमास् इत्यनेन नासिका स्थाने नस आदेशः, नस् अस् नसः इति तत्र एवं खलु। प्रकृतसूत्रेण विभक्तेः तत्र नाम अनुदात्तत्वं भवति इति भावः। समीचीनं। नैव विभक्तेः प्रकृते अन्तोदात्तता भवति, उदात्तता भवति, ततः शेषनिघातेन अनुदात्तत्वं भवति। सम्यक्। अग्रे मास इत्येतस्य मास् इति आदेशः भवति, तस्य उदाहरणम् अहरहर् जायते मासि मासि इति। मासशब्दात् ङिप्रत्ययः, पद्दन्नो मास् इत्यादिना तस्य मास् इति आदेशः मासि इति भवति। प्रकृतसूत्रेण ऊर्दम्पदाद्यपुम्रैद्युभ्यः इत्यनेन तत्र यः इकारः वर्तते, द्वित्वं भवति खलु मासि मासि, उभयत्रापि यः इकारः वर्तते तस्य उदात्तविधानं भवति, ततः शेषनिघातः भवति। मा इत्यत्र विद्यमानः आकारः अनुदात्तः भवति। सम्यक्। ततः मासि एवं खलु, सि इत्यत्र विद्यमानः इकारः खलु अत्र उदात्तः विहितः। अस्तु। अग्रे मास एतदनन्तरं किं भवति? हृत्, तदनन्तरं निश्। मनश्चिन्मे हृद्, हृद आ इति अस्ति। मनश्चिन्मे हृद आ, हृदः इति प्रयोगः अस्ति। हृदयशब्दात् ङसि एवं खलु। पद्दन्नो मास् इत्यनेन सूत्रेण हृद् इति आदेशः भवति। ततः वस्तुतः ङसि षष्ठी पञ्चमी विभक्तेः एकवचनम्, अतः हृदः इति भवति। प्रकृते ऊडिदम्पदाद्यपुम्रैद्युभ्यः इत्यनेन अकारस्य ङसः यः अस् अवशिष्यते तस्य यः अकारः वर्तते तस्य उदात्तता भवति इति भावः। ततः हृ इत्यस्य यः ऋवर्णः वर्तते तस्य अनुदात्तत्वं भवति इति च। सम्यक्।
ततः निश् इत्येतस्य उदाहरणं मूले प्रदत्तम् अस्ति वा? प्रायः न दृश्यते। निश् एतस्य उदाहरणम् अमावस्यायां निशि काशिकादिषु उदाहरणं द्रष्टुं शक्यते। अत्र न दृश्यते। अत्र उदाहरणद्वयं मम पाठे न दृश्यमानम् अस्ति। सम्यक्। तर्हि तत्र निशा ङि इत्यवस्थायां पद्मन्वमासिदिने निशिति आदेशः भवति। निशीति उच्यते, निशीति सिद्ध्यति। तदा ऊडिदं पदाद्यपुमरेद्युद्भ्यः इत्यनेन विभक्तेः उदात्तता भवति। ततः शेषनिघातः अत्र भवति इति भावः। अग्रे ऊडिदं पदाद्यप् अप् अप् इति अस्ति खलु। ततः पुं, ततः रै, ततः दिब्। तस्य उदाहरणं दीयते। अपां फेनेन अप् इति शब्दः। तर्हि अप् एतस्मात् षष्ठीविभक्तेः बहुवचने आम् इति प्रत्ययः भवति। अपाम् इति उच्यते। ऊडिदं पदाद्यपुमरेद्युद्भ्यः इत्यनेन सूत्रेण विभक्तेः आ इत्येतस्य तत्र उदात्तता भवति। शेषनिघातेन शब्दस्य यः अकारः तस्य अनुदात्तत्वं च भवति इति भावः। सम्यक्। ततः पुम् अर्थात् उदाहरणमुच्यते इति भावः। अभ्रातेव पुंसः प्रकृते पुंसः इति उदाहरणमस्ति। षष्ठीविभक्तेः एकवचने पुंसः इति भवति। ङस् इति प्रत्ययः भवति। तस्य पुंस् अस् पुंसस् सस्य ऋते विसर्गस्ति पुंसः। ऊडिदं पदाद्यपुमरेद्युद्भ्यः इत्यनेन सूत्रेण उदात्तता भवति विभक्तेः अकारस्य। ततः शेषनिघातः अनुदात्तं पदमेकवर्जम् इत्यनेन अनुदात्तता भवति इति भावः। सम्यक्। रै ऊडिदं पदाद्यपुम् उक्तं खलु। पुं रैद्युद्भः पुं रै दिव एवं खलु। तर्हि रै इत्यस्य उदाहरणम् उच्यते। रायो धर्ता विवस्वतः इति अस्ति। एवं खलु। तर्हि तत्र आम् एवं रायो किम् उदाहरणं किं दत्तं? रायो धर्ता विवस्वतः इति। राया वयं रायो धर्ता विवस्वतः इति। राया इत्यपि भवति, रायो इत्यपि भवति उदाहरणं। राया तृतीया विभक्तेः एकवचनान्तं पदं भवति प्रकृते। प्रकृतसूत्रेण तदेव विभक्तेः टा इत्यत्र विद्यमानः यः आ तस्य उदात्तत्वं भवति। शेषनिघातेन अनुदात्तत्वं च प्रकृते भवति इति भावः। समीचीनं। दिव नाम दिव इत्येतदादाय उदाहरणमुच्यते इति शेषः। उपत्वाग्ने दिवे दिवे इत्यस्ति। दिवशब्दात् चतुर्थीविभक्तेः एकवचने ङे तस्य ए अवशिष्यते। दिवे। ऊडिदं पदाद्यपुमरेद्युद्भ्यः इत्यनेन उदात्तता भवति। ततः शेषनिघातः अनुदात्तं पदमेकवर्जम् इत्यनेन दकारात् परतः यः एकारः वर्तते तस्य अनुदात्तविधानं प्रकृते भवति इति उदाहरणगतः महानेव विशेषः अस्मिन् सूत्रे अस्माभिः दृष्टः। अग्रे सूत्रं वर्तते अष्टनो दीर्घात्। तदपि पठनीयं वर्तते। तत्सूत्रम् अस्माभिः अग्रिमे पाठे एव पठिष्यते। यतः तत्र व्याख्यायामपि केचन विचाराः विशिष्टाः कृताः दृश्यन्ते। शेखरे तु विशिष्टाः विचाराः भवन्त्येव। भवतु। एवञ्च अद्यतनपाठं वयम् अत्रैव उपसंहरेम। मङ्गलं कुर्याम। मुनित्रयं नमस्कृत्य तदुक्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रारहन्ती चणैर्गुण्यैर्महर्षिभिरहरदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। एवञ्च स्वरप्रकरणे तत्रापि प्रत्ययस्वरप्रकरणम् इति प्रकरणस्य द्वितीयः अयं पाठः अस्माकं क्रमे सम्पन्नताङ्गतः
नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।